कुरुक्षेत्रे समवेतयुत्सवः मामकाः पाण्डवश्चैव किमकुर्वत सञ्जयवाच दृष्टं नु पाण्डवानीकं योढं दुर्योधनः सदा आचार्यमुपसंहृत्य राजा वचनमब्रवीत् पश्यन्त पाण्डवपुत्राणाम् आचार्यमहति च मो योढं ध्रुवदपुत्रीणां तव शिष्यान् धीमता अत्र सूर्यमहेश्वासः भीमार्जुनसमायुधिः उदारो विहानश्च द्रुपदश्च महारथः दुष्टकेतुशेखिदानः काशीराजश्च वीरवान् पुरजितु कुण्डीभोजश्च सेव्यश्च नरपुङ्गवः उदा मनुष्यश्च विक्रान्तः उत्तमोजश्च वीरवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथः अस्माकं तो विशिष्टाय तानि पूर्णविचोत्तम नायकमं सैन्यस्य सन्याद्यं प्राणविद्यते।